ॐ श्री गणेशाय नमः। अथ बटुकभैरवस्तोत्रम्। वन्दे बालं स्फटिकसदृशं कुन्तलोलासिवक्त्रं दिव्याकल्पैर्नवमणिमयै किङ्किणीनूपुराढ्यै दीप्ताकारं विशदवदनं सुप्रसन्नं त्रिनेत्रं हस्ताब्जाभ्यां बटुकमनिशं शूलदण्डौ दधानम्। ॐ लं पृथ्वीतत्त्वात्मकं गन्धं श्रीमद् आपद्युदाहरणबटुकभैरवप्रीतये समर्पयामि नमः। ॐ हं आकाशतत्त्वात्मकं पुष्पं श्रीमद् आपद्युदाहरणबटुकभैरवप्रीतये समर्पयामि नमः। ॐ यं वायुतत्त्वात्मकं धूपं श्रीमद् आपद्युदाहरणबटुकभैरवप्रीतये घ्रापयामि नमः। ॐ रं अग्नितत्त्वात्मकं दीपं श्रीमद् आपद्युदाहरणबटुकभैरवप्रीतये निवेदयामि नमः। ॐ शं सर्वतत्त्वात्मकं ताम्बूलं श्रीमद् आपद्युदाहरणबटुकभैरवप्रीतये समर्पयामि नमः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खरपरासी स्मरान्तकृत रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालसमनः कलाकाष्ठतनुकवि त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुभैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्र त्रिसखी च त्रिलोकभृत् त्रिवृत्तः तनयोडिम्ब शान्तः शान्तजनप्रिय बटुको बटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः सौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिनिधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जम्भृणो मोहनस्तम्भे मारणः क्षोभणस्तथा शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बलिभुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो अष्टभूतनिषेवितः कामी कलानिधिः कान्त कामिनी वशकृद्वशी अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः मया ते कथितं देवी रहस्य सर्वकामदं य इदं
पठते स्तोत्रं नामाष्टशतमुत्तमं न तस्य दुरितं किञ्चिन्न च भूतभयं तथा न शत्रुभ्यो भयकिञ्चित् प्राप्नुयान्मानवः क्वचित् पातकेभ्यो भयं नैव पठेत् स्तोत्रमतः सुधीः मारी भय राज भय तथा चौराग्निजे भय उत्पातके भय चैव तथा दुःस्वप्नजा भय बन्धने च महाघोरे पठेत् स्तोत्रमन्यधि सर्वं प्रशममायाति भयं भैरवकीर्तनात्। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खरपरासी स्मरान्तकृत रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालसमनः कलाकाष्ठतनुकवि त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुभैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्र त्रिसखी च त्रिलोकभृत् त्रिवृत्तः तनयोडिम्ब शान्तः शान्तजनप्रिय बटुको बटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगंबरः सौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिनिधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जम्भृणो मोहनस्तम्भे मारणः क्षोभणस्तथा शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बलिभुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो अष्टभूतनिषेवितः कामी कलानिधिः कान्त कामिनी वशकृद्वशी अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः मया ते कथितं देवी रहस्य सर्वकामदं य इदं पठते स्तोत्रं नामाष्टशतमुत्तमं न तस्य दुरितं किंचिन्न च भूतभयं तथा न शत्रुभ्यो भयकिंचित् प्राप्नुयान्मानवः क्वचित् पातकेभ्यो भयं नैव पठेत् स्तोत्रमतः सुधीः मारी भय राज भय तथा चौराग्निजे भय उत्पातके भय चैव तथा दुःस्वप्नजा भय बन्धने च महाघोरे पठेत् स्तोत्रमन्यधि सर्वं प्रशममायाति भयं भैरवकीर्तनात्।
ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खरपरासी स्मरान्तकृत रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालसमनः कलाकाष्ठातनुकवि त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुभैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्र त्रिसखी च त्रिलोकभृत् त्रिवृत्तः तनयोडिम्ब शान्तः शान्तजनप्रिय बटुको बटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगंबरः सौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिनिधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जम्बृणो मोहनस्तम्भे मारणः क्षोभणस्तथा शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बलिभुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो अष्टभूतनिषेवितः कामी कलानिधिः कान्त कामिनी वशकृद्वशी अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः मया ते कथितं देवी रहस्य सर्वकामदं य इदं पठते स्तोत्रं नामाष्टशतमुत्तमं न तस्य दुरितं किञ्चिन्न च भूतभयं तथा न शत्रुभ्यो भयः किंचित प्राप्नुयान्मानवः क्वचित् पातकेभ्यो भयं नैव पठेत् स्तोत्रमतः सुधिः मारीभय राजभय तथा चौराग्निजे भय उत्पातके भय चैव तथा दुःस्वप्नजा भय बन्धने च महाघोरे पठेत् स्तोत्रमन्यधि सर्वं प्रशममायाति भयं भैरवकीर्तनात् ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खरपरासी स्मरान्तकृत रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालसमनः कलाकाष्ठातनुकवि त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः
अभिरुभैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्र त्रिसखी च त्रिलोकभृत् त्रिवृत्तः तनयोडिम्ब शान्तः शान्तजनप्रिय बटुको बटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः सौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिनिधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जम्भृणो मोहनस्तम्भे मारणः क्षोभणस्तथा शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बलिभुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो अष्टभूतनिषेवितः कामी कलानिधिः कान्त कामिनी वशकृद्वशी अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः मया ते कथितं देवी रहस्य सर्वकामदं य इदं पठते स्तोत्रं नामाष्टशतमुत्तमं न तस्य दुरितं किञ्चिन्न च भूतभयं तथा न शत्रुभ्यो भयः किञ्चित् प्राप्नुयान्मानवः क्वचित् पातकेभ्यो भयं नैव पठेत् स्तोत्रमतः सुधीः मारीभय राजभय तथा चौराग्निजे भय उत्पातके भय चैव तथा दुःस्वप्नजा भय बन्धने च महाघोरे पठेत् स्तोत्रमन्यधि सर्वं प्रशममायाति भयं भैरवकीर्तनात् ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खरपरासी स्मरान्तकृत रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालसमनः कलाकाष्ठातनुकवि त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभिरुभैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रोज्ज्वलन्नेत्र त्रिसखी च त्रिलोकभृत् त्रिवृत्तः तनयोडिम्ब शान्तः शान्तजनप्रिय बटुको बटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः
भिक्षुकः परिचारकः धूर्तो दिगम्बरः सौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिनिधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जम्भृणो मोहनस्तम्भे मारणः क्षोभणस्तथा शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बलिभुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो अष्टभूतनिषेवितः कामी कलानिधिः कान्त कामिनी वशकृद्वशी अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः मया ते कथितं देवी रहस्य सर्वकामदं य इदं पठते स्तोत्रं नामाष्टशतमुत्तमं न तस्य दुरितं किञ्चिन्न च भूतभयं तथा न शत्रुभ्यो भयः किञ्चित् प्राप्नुयान्मानवः क्वचित् पातकेभ्यो भयं नैव पठेत् स्तोत्रमतः सुधीः मारीभय राजभय तथा चौराग्निजे भय उत्पातके भय चैव तथा दुःस्वप्नजा भय बन्धने च महाघोरे पठेत् स्तोत्रमन्यधि सर्वं प्रशममायाति भयं भैरवकीर्तनात्।